नमो नमः. जयतु संस्कृतं, जयतु भारतम्. वंदे मातरम, वंदे मातरम, वंदे मातरम, वंदे मातरम. एत बालकः दर्शयामि वस्तेजो भारतीवर्षस्य अस्य मृत्तिका शीर्षा वन्द्या भूमिरियं बलिदानस्य. वंदे मातरम, वंदे मातरम, वंदे मातरम, वंदे मातरम. उत्तरभागे रक्षणकर्ता नगाधिराजो विख्यातः. दक्षिणदेशे पदच्छालको महासागरः प्रख्यातः. पश्यति गंगा यमुना तीरं परमपावनं भूलोके. स्थाने स्थाने यद् दिव्यत्वं नैव सुराणामपि नाके. एकमेव तद्स्थानं चेतद्देवानामवतारस्य अस्य मृत्तिका शीर्षा वन्द्या भूमिरियं बलिदानस्य. वन्दे मातरं, वन्दे मातरं, वन्दे मातरं, वन्दे मातरम्. रजपूतानामेतत्स्थानं खड्गे येषाम् अभिमानः. धर्मरक्षणे युद्धे मरणं यैर्मन्यते सम्मानः. अत्रैवासीत् प्रतापवीरो विश्वेऽस्मिन् यो बहुमान्यः. शीलरक्षणे भस्मीभूतः यत्रासंख्यः पद्मिन्यः. रजः सपूतं द्विरिपदाब्जः स्थानं चेत्तद्देशस्य अस्य मृत्तिका शीर्षा वन्द्या भूमिरियं बलिदानस्य. वन्दे मातरं, वन्दे मातरं, वन्दे मातरं, वन्दे मातरं. वङ्गोऽयं युद्धरणी हरिता मनोहारिणी सर्वत्र. निजराष्ट्रार्थं सिद्धा मरणे सन्ति बालका अत्यत्र. रामकृष्ण गौराङ्ग विवेकानन्दः प्रमुखः यत्रासन्. अरविन्दः क्रान्तिकारकः शान्तिपूजका यत्रासन्. जन्मभूमिर्यनेताजः प्रख्यातस्य सुभाषस्य अस्य मृत्तिका शीर्षा वन्द्या भूमिरियं बलिदानस्य. वन्दे मातरं, वन्दे मातरं, वन्दे मातरं, वन्दे मातरम्. एत बालकः दर्शयामि वस्तेजो भारतीवर्षस्य अस्य मृत्तिका शीर्षा वन्द्या भूमिरियं बलिदानस्य. वन्दे मातरं, वन्दे मातरं, वन्दे मातरं, वन्दे मातरम्. धन्यवादः.